नमस्ते प्रिय प्रेक्षकः अत्र श्रीमदा वेदव्यासेन विरचितायाः भगवद्गीतायाः ज्ञानकर्मसन्न्यासयोगमिति चतुर्थ अध्यायात् स्वीकृतः 31तमः श्लोकः अहमत्र पठामि। यज्ञशिष्टामृतभुजो यान्ति ब्रह्मसनातनं नायं लोकोऽस्त्ययज्ञस्य कुतोऽन्याः कुरु सत्तमा। अथ श्लोकस्य पदच्छेदः। यज्ञशिष्टामृतभुजः यान्ति ब्रह्म सनातनं न अयं लोकः अस्ति अयज्ञस्य कुतः अन्याः कुरु सत्तमः। अनन्तरं श्लोकस्य अन्वयः। यज्ञशिष्टामृतभुजः सनातनं ब्रह्म यान्ति अयं लोकः अयज्ञस्य न अस्ति भो कुरु सत्तमः कुतः अन्याः। अन्ते श्लोकस्य सारांशश्च भो कुरुत्तमः। यज्ञकर्मणः अवशिष्टम् अमृतमिति ज्ञातम् अन्नं भक्षयन् नरः योगी नित्यं ब्रह्मं प्राप्नोति। यज्ञम् अकुर्वतः अस्मिन् लोके सुखं न अधिगच्छति च। ऐहिकलोकसुखम् अलभ्यमानस्य अस्य कुतः परलोकसुखं मोक्षं च लभेत इति भगवान् कृष्णः अर्जुनं प्रति उपदिशति। धन्यवादः।